अस्तु मान्यः। मङ्गलाचरणं कुर्मः। यस्य ज्ञानदया सिन्धोरगाधस्यानघावुना सेव्यतामक्षयो धीरा सर्षिये चामृताय च। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः। नमस्ते महोदय। नमो नमः। श्रूयते खलु? आं श्रूयते। वयं गते पाठे यद्यत् पठितवन्तः तद् एकवारं स्मरामः। वयं तावत् अमरकोशः इत्याख्यं ग्रन्थं व्याख्यासहितं व्याकरण विचारपूर्वकं पठन्तः स्मः। अस्य ग्रन्थस्य तत्र त्रयोदशः पाठः। तत्रापि प्रथमकाण्डस्य प्रथमवर्गस्य अस्माकं क्रमे त्रयोदशः पाठः गतपाठः प्रवृत्तः। अत्र बुद्धस्य 18 नामानि यानि वर्तन्ते तेषां श्रवणं किमर्थं च तथा नामकरणं बुद्धस्य जातं वर्तते इति एषः विचारः अस्माभिः कृतः। सर्वज्ञः सुगतो बुद्धो धर्मराजस्तथा गतः समन्तभद्रो भगवान् मारजिल्लोकजिज्जिनः षडभिज्ञो दशबलो द्वयवादी विनायकः मुनीन्द्रः श्रीघ्नः मुनीन्द्रः श्रीगणः शास्ता मुनिः शाक्यमुनिस्तु यः मुनिः मुनिः एतावत् पर्यन्तं तत्र बुद्धस्य नामानि गते पाठे पठितानि। अयं त्रयोदशः पाठः प्रवृत्तः आसीत्। अधुना तावत् अस्मत्क्रमे तत्र चतुर्दशः पाठः अस्य ग्रन्थस्य आरब्धः भवति। तत्र आदौ वयम् एकं श्लोकं पठित्वा पश्चात् भवतां प्रश्नोत्तरं स्वीकरिष्यामः। प्रश्नोत्तरसमाधानं पश्चात् कुर्मः। सप्तशाक्यनामानि इति तदर्थं गतश्लोकस्य पादपूर्तिः शाक्यमुनिस्तु यः एवं क्रियते, परन्तु इतः विषयान्तरम् आरभ्यते। नाम शाक्यमुनेः सप्तानां नामानाम् अत्र नाम्नाम् अत्र उल्लेखः वर्तते। गौतमबुद्धस्य नामान्तरं शाक्यमुनिः अस्ति इति केचित्, तस्य एव पर्यायशब्दाः इतोपि अत्र। नाम शाक्यमुनित्वेन यदा गौतमबुद्धः प्रसिद्धः आसीत् तदा तस्य शाक्यमुनित्वेन अन्येषां नाम्नाम् अत्र उल्लेखः कृतः अस्ति इति प्रतिपादयन्ति केचन। शाक्यमुनिस्तु यः स शाक्यसिंहः सर्वार्थ सिद्ध शौद्धोदनिदश्च शौद्धोदनिश्च सः। एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट। स शाक्यसिंहः सर्वार्थ एतावत्पर्यन्तम् एकः पादः। शसा स शाक्यसिंहः सर्वार्थ सिद्धशौद्धोदनिश्चयसः सिद्धशौद्धोदनिश्च सः सिद्धः शौद्धोदनिः च सः एवं विग्रहः। गौतमश्चार्कबन्धुश्च मायादेवी सुतश्च सः एवं अत्र अस्य पाठः करणीयः। अस्तु, शाक्यमुनिस्तु यः इत्यतः आरभ्य कथम् अत्र व्युत्पत्तयः प्रदर्श्यन्ते इति एकवारं व्याख्यातारम् अनुसरामः। मया क्षणम् रिकार्ड् आरब्धमस्ति खलु? आम्, आरब्धमस्ति। दर्शयामि। दृश्यते खलु? PDF दृश्यते? आं महोदय, दृश्यते। प्रथमं नाम भवति शाक्यमुनिः।
शाक्यमुनिः इति शाक्यमुनिस्तु यः तत्र गते शकः अभिजनः अस्य इति गते तत्र अभिजनशब्दस्य बहवः अर्थाः भवन्ति जातिः इत्यर्थे अपि अभिजनशब्दः प्रयुज्यते तत्र जन्मभूमिः कुलं वंशः एतादृशाः बहवः अर्थाः अभिजनशब्दस्य भवन्ति तर्हि शकः इति अभिजनः वर्तते यस्य सः शाक्यः भवति इति अत्र उच्यमानं वर्तते शक धातु अच् प्रत्ययं कृत्वा शकः शक इति शब्दः सिद्धः भवति जातिभेदः मानवेषु तत्र एते शकाः एते हूणाः एते आर्याः एते द्राविडाः एवं रीत्या विभागः क्रियते खलु देश विशेषं पुरस्कृत्य कश्चन भागः क्रियते विभागः क्रियते अतः एवमेव मानवानां कश्चन समुदायः शक नाम्ना व्यवह्रियते तादृशः शकः नाम जातिः वर्तते यस्य हम्म, षण्डिकादिभ्यो ञः अनेन सूत्रेण ञ ञ ञ इति प्रत्ययः ञ एषः पश्यन्तु अत्र ञ य ञ इति प्रत्ययः भवति तर्हि अत्र शाक ञ एतस्य य अवशिष्यते शाक य आदिवृद्धिर्जायते शाक य यस्य च ककारोत्तरवर्गणः इत्यस्य अकारस्य लोपः भवति शाक य शाक्य इति रूपं सिद्धं भवति सम्यक् तर्हि अत्र शाक्यमुनिः हम्म, अन्ते वदिष्यति अत्र पश्यन्तु शाक्यश्चासौ मुनिश्च इति कर्मधारय परन्तु ततः पूर्वं शाक्यशब्दविषये एव चर्चां कुर्वन् अस्ति शाक्यशब्दस्य एका व्युत्पत्तिः तु एषा उक्ता नाम शक इति अभिजनः जातिः अथवा वंशः वर्तते यस्य सः शाक्यः वर्तते यद्वा नाम अथवा एवमपि अत्र व्युत्पत्तिः सम्भवति कथं शाकवृक्षप्रतिच्छन्नं वासं यस्मात् च चक्रिरे तस्मात् इक्ष्वाकुवंश्यास्ते शाक्याः इति भुवि स्मृताः इत्यागमात् नाम एवम् आगमः अस्ति एवं श्रवणम् एवं श्रुतिः अस्ति श्रूयते नाम शाकवृक्षादिप्रतिच्छन्नं वासं नाम ते आवासार्थं शाकानां वृक्षाणाम् आलम्बनं स्वीकुर्वन्ति ते के ते इक्ष्वाकुवंश्याः वर्तन्ते इक्ष्वाकुकुले एव जाताः सन्ति एते के शाक्याः इक्ष्वाकुकुलं च प्रसिद्धं वर्तते अतः तत्र भवाः एते शाक्याः सन्ति अतः शाके भवः दिगादिभ्यो प्रश्नः पृच्छामि किम् वदन्तु अत्र शाक्यश्च असौ मुनिश्च हम्म, अ, तत्र द्वन्द्वसमासः न भवति वा द्वन्द्वश्चेत् तर्हि शाक्यमुनि इति द्विवचने हा वर्तते मुनि इति भवति तदेव। शाक्यमुनिः इति कर्मधारयः श्रेणिः भवति शाक्यानां मुनिः अपि भवति वा आं शक्यते तथा विवक्षा चेत् तथा वक्तुं शक्यते शाक्येषु मुनि शाक्येषु ओ एवं शाक्येषु मुनिः इति वक्तुं शक्यते अतः शाक्यानां मुनिः इति निर्धारणषष्ठी न समस्यते हा षष्टिः न अस्तु निर्धारणे इति निषेधः अस्ति शाक्येषु मुनि अस्तु आ, आ, तथा धन्यवादः अतः दिगादित्वात् यत् दिगादिभ्यो यत् इति किञ्चन सूत्रमस्ति तेन दिगादिगणे अस्य शब्दस्य पाठः क्रियते अतः यत् प्रत्ययः सति शाक य शाक्य इति शब्दः सिद्धः भवति तद्वंशावतीर्णो मुनिः नाम तस्मिन् वंशे जातः अवतीर्णः अवतीर्णः नाम लब्धजन्म यः कश्चन मुनिः सः मुनिः शाक्यमुनिः इति गौतमबुद्धः इत्यर्थः इति शाक्यमुनिः इति शब्दस्य विषये विशेषः अग्रे अस्ति सः शाक्यसिंहः नाम यः शाक्यमुनिः अस्ति सः एव शाक्यसिंहः इत्यपि उच्यते शाक्यशब्दस्य व्युत्पत्तिः द्विधा उक्ता खलु तथा चिन्तनीयम् ततश्च शाक्यः सिंह इव एवं विग्रहः क्रियते
तत्र सिंह शब्दः यः अस्ति सः सिच धातोः सिद्ध्यति। अग्रे आगच्छति तद् विस्तरेण तस्य विषये वयं चर्चां करिष्यामः। अ, सिच धातोः औणादिकप्रत्ययः भवति। सिचेः संज्ञायां हनुमौ कश्च तत्र सिच क प्रत्यय क एतस्य अ अवशिष्यते सिच अ किञ्च उणादिसूत्रेणैव तत्र चकारस्य हकारादेशः क्रियते धातोः नुमागमश्च क्रियते अतः नुम् एतस्य अनुस्वारः भवति सि न ह अ नकारस्य अनुस्वारः सि सि अनुस्वारः ह अ सिंह इति एवम् अत्र यद्यपि अत्र सिंहशब्दस्य व्युत्पत्तिः न दत्ता अस्ति पार्थक्येन यदा सिंहशब्दः व्याख्यास्यते तदा अग्रे प्रदास्यते व्युत्पत्तिः सिंहशब्दस्य सद्यः तु सिंहशब्दस्य प्रसिद्धः अर्थः स्वीकर्तुं शक्यते अतः शाक्यः सिंह इव अत्र उपमितं व्याघ्रादिभिः सामान्या प्रयोगे इत्यनेन समासः भवति नाम सः शाक्यः सिंह इव अस्ति यथा पुरुषः व्याघ्रः इव पुरुषव्याघ्रः इति उदाहरणम् अपि श्रूयते खलु उपमितं व्याघ्रादिभिः सामान्यप्रयोगे इत्यादि सूत्राणाम् उदाहरणं तथा श्रूयते तद्वत् प्रकृतेऽपि नाम लाक्षणिकः प्रयोगः एषः भवति उपमा अत्र सिंहेन सह कृता भवति यद्यपि शाक्यः सिंहः न यथा सिंहो माणवकः इत्यादिषु वदन्ति नाम माणवकः तथा सुदृढः अस्ति दृढकायः अस्ति सिंह इव दृश्यते इति तद्वदेव अत्र शाक्यः सिंहः इव अस्ति तस्य सिंहत्वं शरीरदृष्ट्या वा अथवा धर्मरक्षणे सिंहः नाम सिंहशब्दः वीरार्थे अपि प्रयुज्यते बहवः अर्थाः स्वीकर्तुं शक्यन्ते अतो धर्माचारे सः सिंहत्वं भजते तथा सः दृढः वर्तते इति भावः समीचीनम् हा अस्तु अग्रे पश्यन्तु अत्र सर्वार्थसिद्धः पश्यन्तु सर्वार्थेषु सिद्धः निष्पन्नः व्याख्याता कथयति सिद्धशुष्कपक्वबन्धैश्च इत्यनेन समासः भवति सर्वार्थेषु सिद्ध नाम सर्वेपि ये अर्थाः सन्ति शास्त्रार्थाः वा धर्मनिमित्तं यत्किमपि प्रयोजनं वर्तते तदपि अर्थशब्देन अत्र गृहीतुं शक्यते अर्थशब्दस्य प्रयोजनार्थोऽपि भवति अतः सर्वेपि येऽपि अर्थाः वर्तन्ते तेषु सिद्धः अस्ति सः तादृशः सर्वार्थसिद्धः अस्ति सर्वः अर्थः सिद्धः यस्येति वा एवं विग्रहः अपि भवति न क्षन्तव्यं बहुव्रीहिः अपि भवति सर्वः अर्थः सिद्धः यस्य सर्वोऽपि अर्थः आत्मा कः अस्ति लोकः कः अस्ति परलोकः कः अस्ति इहलोकस्य व्यवहारः कः अस्ति सर्वेषां शब्दानाम् अर्थः कः लौकिकस्य प्रत्यक्षस्य अप्रत्यक्षस्य सर्वस्यापि विषयस्य अर्थः सिद्धः अस्ति यस्य सः सर्वार्थसिद्धः वर्तते सर्वशब्दस्य व्युत्पादनं तदेव सर्वधातोः अथवा सृधातोः वन् प्रत्ययं कृत्वा सिद्ध्यति विगते पाठे चर्चितमासीत् तत्र अर्थ अर्थ इति शब्दस्तु तत्र अर्थ इति धातुरेव अस्ति अर्थ उपयाञ्चायाम् इति तस्मात् घञ् प्रत्ययं कृत्वा धनं कारणं प्रयोजनं एवं रीत्या बहुषु शब्देषु बहुषु अर्थेषु अर्थशब्दः प्रयुज्यते अतः सिद्धशब्दस्तु अस्माभिः पूर्वं साधितः एव अस्ति शिदु धातोः क्तप्रत्ययं कृत्वा सिद्धशब्दः सिद्धः भवति इति गते पाठे चर्चितः आसीत् अतः एवं द्विधा विग्रहं कृत्वा सर्वार्थसिद्धशब्दः अस्माभिः अवगन्तुं शक्यः अग्रे पश्यन्तु अग्रिमं नाम गौतमबुद्धस्य अथवा शाक्यमुनेः शौद्धोदनिः सः कः अस्ति शौद्धोदनिः अस्ति अत्र पश्यन्तु किं कथयति शुद्धः ओदनः अस्य शकन्ध्वादित्वात् अत्र पररूपं भवति शुद्धोदनस्य अपत्यम् एतदहं वदामि पश्यन्तु
अत्र पश्यन्तु। शुद्धशब्दः आदौ अत्र अस्माभिः बहुव्रीहिः कृतः खलु। तर्हि तत्र शुद्धः ओदनः यस्य शुद्ध ओदन इत्यनयोः मध्ये समासः भवति। इदानीम् अत्र शुद्ध इत्यत्र यः अकारः अस्ति ओ इत्यत्र ओदन इत्यत्र च यः ओकारः अस्ति अनयोः वृद्धिः प्राप्ता भवति केन वृद्धिरेचि इत्यनेन सूत्रेण परन्तु सा वृद्धिः नात्र भवति नाम अत्र न भवति कुतः न भवति शकन्द्वादिगणे अस्ति। शकन्ध्वादिषु पररूपं वाच्यम् इत्यनेन पररूपं भवति अतः अकार ओकारस्य स्थाने ओकारः एव भवति अतः तत्र शुद्धो दन इति शब्दः सिद्धः भवति शुद्धं शुद्धः ओदनः इदानीं किमर्थं शुद्धोदन एषः उच्यते इत्यत्र तु बुद्धानाम् ऐतिह्यं ये जानन्ति ते एव प्रष्टव्याः अहम् अस्मिन् विषये अधिकं न जानामि तथापि एकवारं यत्नः कर्तुं शक्यते वस्तुतः ओदनः नाम यदि तु अत्र लौकिकः ओदनः एव गृहीतः यः ओदनः अस्माभिः भुज्यते अन्नम् इत्यपि यस्य कृते व्यवहारः अस्ति तर्हि अपि सङ्गतिः भवितुमर्हति नाम तेन तथा ओदनः अर्ज्यते यत्र हिंसा न भवति ओदनस्य अर्जने अपि सः प्राणिनां रक्षणं करोति क्षेत्रे कथं तस्य वपनं सङ्कलनं सञ्चयः बौद्धानां जैनिनाम् एतादृशनियमाः बहु कठोराः भवन्ति जीवहिंसां नाङ्गीकुर्वन्ति अतः तथा रीत्या विना हिंसां प्राप्तः अस्ति यः ओदनः तादृशः विकाररहितः शुद्धः ओदनः अस्य वर्तते यस्य प्राप्तौ कापि हिंसा अथवा कापि तत्र धर्मगता अशुद्धिर्नास्ति तादृशः कश्चन शुद्धोदनः तस्य शुद्धोदनस्य अपत्यम् अर्थात् पुत्रः एषः आसीत् कः शाक्यमुनिः तस्मिन् अर्थे अत्र अत इय इत्यनेन औणादिकः इय इति प्रत्ययः भवति तर्हि इय प्रत्ययस्य इञकारस्य इति संज्ञा भवति लोपः भवति तद्धितेषु किमस्ति तत् तद्धितेषु चामादेः इत्यनेन आदिवृद्धिर्भवति उकारस्य औकारः भवति शौद्धोदन इ यस्येति च इत्यनेन नकारोत्तरवर्तिनः अकारस्य लोपः भवति शौद्धोदन इ मेलनेन शौद्धोदनि पुनः विभक्तिकार्यं भवति सस्य ऋतुविसर्गे सति शौद्धोदनिः इति रूपं सिद्धं भवति अतः एवं रीत्या अस्य पितुः नाम शुद्धोदनः इति आसीत् अतः शुद्धोदनस्य अपत्यम् अस्ति एषः शौद्धोदनिः तादृशः इति अत्र अभिप्रायः वर्तते तदेव अत्र उक्तमस्ति शुद्धः ओदनः अस्येति शकन्ध्वादित्वात् पररूपं भवति शुद्धोदनस्य अपत्यम् अतीय इत्यादिकम् गौतमस्य अयं शिष्यः एकक्षणम् अग्रिमः शब्दः आम् सत्यं सत्यम् अत्र पश्यन्तु शौद्धोदनि इति शब्दः सम्पन्नः गौतमश्च गौतमः इति अस्ति तर्हि अग्रे पश्यन्तु गौतमस्य अयम् इति अर्थे अयं कः शिष्यः इति अस्ति इति अर्थे गौतमशब्दात् अत्र किमस्ति तस्येदम् इत्यनेन अण प्रत्ययः भवति तद्धितः तद्धित अण प्रत्ययः गौतम अण आदिवृद्धिः गौतम यस्येति इत्यनेन अलोप गौतम गौतमः अतएव गौतमबुद्धः इति वदन्ति खलु इति अस्ति गौतमशब्दस्तु तत्र इत्थं व्याख्यायते एतत् गोभिः ध्वस्तं तमः यस्य नाम गोभिः यस्य तमः नाम अंधकार अज्ञानरूपी अंधकारः यः अस्ति सः नाशितः यैः गोभिः सः गौतमः अस्ति इति तद्विषये उच्यते गौतमशब्दस्य व्युत्पत्तिः उच्यते तादृशस्य गौतमस्य एषः शिष्यः भवति कः शाक्यमुनिः अतः गौतम इत्यपि अस्य नाम प्रसिद्धं जातम् समीचीनम् एवं रीत्या अत्र अवगन्तव्यम् अर्कबन्धुश्च इति अस्ति अग्रिमं नाम किमस्ति अर्कबन्धुः तर्हि अस्मिन् विषये किं कथ्यते अर्कस्य बन्धुः कुतः सूर्यवंशजत्वात् इक्ष्वाकुकुलं सूर्यवंशम् इत्यपि उच्यते खलु
अतः सूर्यस्य नामान्तरं भवति किम्? तत्र अर्कः। अर्कः इति सूर्यस्य पर्यायशब्दः भवति, अग्रे वयं पठिष्यामः। अर्कस्य बन्धुः इति विग्रहः अत्र क्रियते। अतः अर्कशब्दः बन्धुशब्दः इत्यनयोः अपि यदि वयं व्युत्पत्तिं चिन्तयामः तर्हि अर्च इति धातोः घञ् प्रत्ययं कृत्वा चकारस्य कुत्वं कृत्वा अर्कशब्दः सिद्धः भवति। एवमेव तत्र बन्धुशब्दं यद्यपि अग्रे आगच्छति, परन्तु अत्रैव यदि बन्धुशब्दस्य विषये अपि चर्चा करणीया तर्हि बन्धने। हरिः ओं मान्या, मम शब्दः श्रूयते खलु? आम्, अधुना श्रुतवन्तः, ते किञ्चित् भग्नः हा जातः। हा हा। एवमेव बन्धने इति धातोः तत्र उणादिप्रत्ययः भवति उ प्रत्ययः, तेन उ प्रत्ययेन बन्धु इति उ प्रत्ययं कृत्वा बन्धुशब्दः अपि सिद्धः भवति। अतः अर्कस्य एषः बन्धुः भवति। बन्धुशब्दस्य बहवः अर्थाः भवन्ति, सगोत्रः, बान्धवः, ज्ञातिः, स्वजनः, एतादृशाः अग्रे अर्थाः वक्ष्यन्ते। अतः अर्कवंश्यः एव एषः इति कृत्वा अर्कबन्धुः इत्यपि वदन्ति। सम्यक्। एवमेव अन्यद् अर्कशब्दस्य पर्यायशब्दं पुरस्कृत्य, बन्धुशब्दस्य पर्यायशब्दं पुरस्कृत्य अन्यानि नामानि वयमपि कल्पयितुं शक्नुमः, परन्तु अमरकोशेन एतानि प्रसिद्धानि नामानि अस्य पर्यायशब्दाः अस्य परिगणिताः वर्तन्ते। अग्रे अस्ति मायादेवी सुतश्च यः। मायादेवी सुतः इति अस्ति, पश्यन्तु अत्र। माया चासौ देवी च मायादेवी, आदौ मायादेवी एतस्यैव विग्रहः उच्यमानः अस्ति। माया इति शब्दं यदि वयं पश्यामः तर्हि तु तत्र मा इति धातोः माच्छाससिसुभ्यो यः इति उणादिसूत्रेण य प्रत्ययः भवति। मा य अजाते तष्टापि तेन नटापि सति माया इति रूपं सिद्धं भवति। देवी शब्दस्तु देव शब्दात् ठिड्ढाणे द्वे सच् इत्यादि सूत्रम्। आदौ तु दिव शब्दात् तत्र दिव धातोः तत्र अच् प्रत्ययः क्रियते, देवशब्दः साध्यते। पुनश्च तस्य पचादिगणे टित्वात् पाठः कृतः भवति देवट् इति। पुनः टिड्ढाणे द्वे सचि तेन नी प्रत्ययं कृत्वा देवी शब्दः सिद्धः भवति। माया चासौ देवी च मायादेवी, तस्य मातुः नाम आसीत्, तस्याः सुतः मायादेवी सुतः। तत्र सुतशब्दविषये प्रायः पूर्वमपि अस्माकं चर्चा जाता आसीत्। सु धातोः क्तप्रत्ययं कृत्वा सुतशब्दः पुत्रार्थकः सिद्धः भवति इति अस्ति शाक्यमुनेः नाम्नां विशेषः। अत्र उक्तं खलु अन्ते पश्यन्तु, सप्तशाक्यस्य, सप्त इमानि नामानि शाक्यस्य वर्तन्ते। समीचीनम्। एषा पङ्क्तिः तु मया गतपाठे पठिता एव आसीत्। यद्यपि वेदविरुद्धार्थानुष्ठातृत्वात् जिनशाक्यौ नरकवर्गे वक्तुमुचितौ, तथापि देवविरोधित्वेन बुद्धि उपारोहात् अत्रैव उक्तौ। तत्सर्वं सद्यः नापेक्षितम्। अतः एषः श्लोकः अद्य अस्माभिः शाक्यमुनिविषये पठितः। अद्य एतावदेव मया पाठ्यते। इदानीं भवतां प्रश्नान् स्वीकरिष्यामि। ततः परं भवताम् अन्येपि प्रश्नाः यदि स्युः वयं तेषां समन्वयनं करिष्यामः। आदौ महोदयः तत्र महोदय, अत्र यः सः इति श्लोके अस्ति खलु, आम् तद् पादपूरणार्थं वा? आम् तथा वक्तुं शक्यते। अपि च किमित्युच्यते, कुत्र अस्ति पश्यन्, शाक्यमुनिस्तु यः सः, नाम यः शाक्यमुनिः अस्ति सः शाक्यसिंहः सर्वार्थसिद्धः शौद्धोदनिश्च सः। सः तु वारत्रयमस्ति खलु, सः हा। अत्र अत्र वारद्वयम्। हा अत्र सः यावत् पर्यायेषु पठितः अस्ति तावत् पर्यायेषु यः एतस्य तत्र अनुषङ्गः करणीयः। यथा यः शाक्यमुनिः, एकक्षणं कः प्रविशति, यः शाक्यमुनिः सः शाक्यसिंहः सर्वार्थसिद्धः
यः शाक्यमुनिः सः शौद्धोदनिश्च इत्यपि अस्ति। एवम् अध्याहारेण पूर्तिः करणीया। यः हाँ। शाक्यमुनिः सः गौतमश्चार्कबन्धुश्च अस्ति। यः शाक्यमुनिः सः मायादेवी सुतश्च अपि अस्ति। वस्तुतः पादपूर्तिः प्रयोजनं भवति। यद्यपि हम्म। एकवारं यः उक्त्वा एकवारं सः इति च उक्त्वा सिद्धः भवति खलु विषयः, परन्तु कदाचित् पादपूर्त्यर्थं तत्र एवं रीत्या शब्दानाम् आलम्बनं स्वीकरणीयं भवति। अनेन श्लोकस्य मर्यादा रक्षिता भवति। श्लोकः उच्चारणदृष्ट्या सरलतां भजते, छन्दोभङ्गः अपि न भवति। अत्र सशाक्य इति दोषेण लिखितं वा? नैव नैव सम्यक् अस्ति। सन्धिकार्यमस्ति, सूत्रमस्ति। एतत्तदो सुलोपो कोरनै समासे हलि, तेन सुलोपः ओ, भवति। सुलोपः भवति। आम् आम् आम्। स शिवः, यथा तद्वत्। अस्तु अस्तु। एष बन्धुः अथवा एष रामः इति यथा तथा। अस्तु अस्तु। अस्तु, समूहे केऽपि प्रश्नाः आगताः आसन्, तान् प्रश्नान् अहं वदामि। रजनीश महोदय पृष्टवान् दनुज इति दनोः दनौ वा जाताः, अस्य पङ्क्तेः कः अर्थः? अस्य पङ्क्तेः मया द्विधा अपि व्युत्पत्तेः अर्थः उक्तः आसीत्। दनोः इति पञ्चमी विभक्तिः स्वीकृत्य समन्वयनं भवितुम् अर्हति। दनोः सकाशात् यः उत्पन्नः इत्यर्थः। सम्यक्। दनौ जातः नाम दनौ यस्य व्युत्पत्तिः, नाम तत्र उत्पादकः यः उत्पादिका या अस्ति दनुः, एवं खलु? दनु काचिदासीत् खलु, सत्यम् इति चिन्तयामि। अ, महोदय महोदय अत्र दनौ इति यः दीर्घ औकारः अस्ति महोदय, हम्म, सप्तमी एकवचने, आमामाम्, धनु इति शब्दस्य सप्तमी एकवचने महोदय। एवमेवमेवं। अस्तु अस्तु महोदय। तर्हि तस्याम् उत्पन्नः इति भावः। स्पष्टम्? स्पष्टं महोदय। सर्वज्ञ इति, सर्व इति धातु हिंसायाम् इत्यर्थे लिखितः, गतौ इत्यर्थे अपि भवति। भवता गतपाठस्य रिकार्डिंग् पुनः श्रुतं वा, अथवा एकवारं श्रुतं महोदय, हा, हा। श्रुतं महोदय। भवान् भवान् उक्तवान् आसीत् महोदय गति इत्यर्थे, अतः महोदय वयम् नैव, अहम् तत्र मया अन्योपि कश्चन विचारः कृतः आसीत्, स्मरति? किमर्थम् अस्य एष शब्दस्य किमर्थम् अस्य एषः शब्द न शृणोतु, किमर्थम् एषः अर्थः तत्र आयाति इत्यत्र काचित् युक्तिः उक्ता आसीत्। युक्तिः उक्ता आसीत्, स्मरति किमपि तादृशम्? अहं वदामि, चिन्ता नास्ति, परन्तु स्मृतिपटले अस्ति किमपि? महोदय, तत्र भवान् उक्तवान् एकं तु सर्व शब्दे महोदय, तत्र अन्य अस्ति महोदय, श्रु धातु वन प्रत्ययं कृत्वा सर्व इत्यपि, परन्तु इति। सर्वधातु पक्षे अपि हिंसार्थकः यः स्वीकृतः तस्मिन् पक्षे अपि एका युक्तिः मया दर्शिता आसीत्। तां तो युक्तिं महोदय पुनः वदामि, चिन्ता नास्ति। पचादे अच इत्यनेन सर्व इति शब्द सिद्धः, तद्भवतु नाम, तत्र तु भवान् उक्तवान्। तद्भवतु नाम, एकः विषयः मया अन्यः कः उक्तः आसीत् इति चेत् धातूनाम् अनेकार्थत्वं भवति। तत्र तु महोदय प्राक् तदपि पूर्वं कदाचित् उक्तवान् आसीत् महोदय, तत्तु अहं स्मरामि महोदय। तदेव तदर्थमेव तदर्थमेव मम प्रश्नः अस्ति महोदय, अत्र सर्वहिंसायाम् इति तु मूल धातु अर्थ तदेव प्रतीयते। एषः विषयः मया पूर्वम् असकृदुक्तः अस्ति। किं नाम, आम् आम्। धातूनां भूसत्तायाम् इत्येव अर्थः भवति इति नास्ति। भू उत्पत्तौ इत्यपि अर्थः भवति। स्वर्गात् भवति, यागात् भवति स्वर्गः। अस्मिन् वाक्ये यागात् स्वर्गः, स्वर्गस्य सत्ता भवति इति अर्थः नास्ति, यागात् स्वर्गस्य उत्पत्तिः भवति इत्यर्थः भवति। भूसत्तायाम् अस्तु धातूनाम् अर्थनिर्देशः पाणिनिना न कृतः अस्ति। उत्तरवर्तिभिः आचार्यैः, भीमसेनः तत्र प्रथमः आसीत्, कश्चन भीमसेनाचार्यः। तत्र व्याकरणशास्त्रस्य इतिहासं पठन्ति चेत् तदा ज्ञायते। अतः धातूनाम् एकः एव अर्थः इदमित्थन्तया भवति इति न। धातूनां
अनेकार्थत्वं भवति इति कश्चन वैयाकरणसिद्धान्तः भवति। अतः अत्र सङ्गत्यनुसारम् अर्थः स्वीकरणीयः, स्वीकर्तुं शक्यते। धातूनाम् अस्तु महोदय। अपेक्षितम् अर्थं अस्तु स्वीकर्तुं शक्यते। अतः यदि तत्र प्रसङ्गानुरोधेन गत्यर्थः अस्ति तर्हि तादृशपि अर्थः उदेति एव। अस्तु महोदय। प्रायः महोदय एवम् अस्ति चेत् महोदय प्रायः मनसि भ्रमः एव जातः महोदय। भ्रमः न भवति, इत्युक्ते पश्यतु अत्र इत्युक्ते महोदय हिंसायाम् इति भिन्न अर्थ एव, पुनश्च तदेव गतौ इति इति तु एवमस्ति, विषये एवमस्ति, सर्वेषामपि धातूनां वयं यत्किमपि बुद्धौ आगच्छति तादृशमर्थमपि स्वीकर्तुं न शक्नुमः। न, वाङ्मये यस्मिन् अर्थे ते धातवः प्रयुक्ताः सन्ति तथा तेषाम् अर्थाः अस्माभिः स्वीकरणीयाः भवन्ति। धातूनाम् अनेकार्थत्वं भवति इत्यत्र स्वयं पाणिनिः प्रमाणमस्ति। सः सूत्रेषु एव कदाचित् धातूनाम् अर्थनिर्देशं करोति। स्पर्धायाम् आङ्ः, कदाचित् कस्यचित् शब्दस्य योजनेनापि धातोः अर्थभेदः भवति। अपह्नवे ज्ञः, अपह्नवे इति अपह्नव इति अर्थे गम्यमाने ज्ञाधातोः किमपि तत्र कार्यं भवति। एतादृशानि बहूनि सूत्राणि सन्ति यत्र पाणिनिना स्वयं धातूनाम् अनेकार्थत्वं प्रकटितम् अस्ति। अतः प्रसिद्धः अर्थः एकः भवति सर्वहिंसायाम्। अर्वाचीनैः प्रसिद्धार्थाः धातूनां लिखिताः, परन्तु सः एव अर्थः धातोः भवति इति नास्ति, बहवः अर्थाः भवन्ति। वः धातोः अर्थद्वयमस्ति। स्यन्दनानुकूलः व्यापारः इति एकः अर्थः अस्ति। उत्थापनं, प्रापणम् इत्यपि एकः अर्थः अस्ति। अत एव भारं वहति नदी वहति उभयोः अर्थद्वयमस्ति। भारं वहति अर्थात् भारम् उत्थाप्य प्रापयति, नदी वहति अर्थात् नद्याः जलं स्यन्दते, तत्र प्रवाहः जायमानः अस्ति, एवं रीत्या अस्ति। अतः धातूनाम् अनेकार्थत्वं सुप्रसिद्धम् अस्ति। इदानीं धातु यथा अत्र पश्यतु, वः आगच्छेत्, वः प्रापणे इति अस्ति। प्रापणं नाम नयनम्। इदानीम् एतेन तु हिन्दी अथवा आङ्ग्लेन तु एतेन तु पश्यन्तु, बहना, झरना, ढोना, ले डाना ढोना, एतत् प्रयोगवशात् लिखितम् अस्ति। वस्तुतः मूले यः अर्थः कृतः अस्ति धातुपाठे, तस्य अर्थः बहना नहीं होता है, ना ही झरना होता है उसका अर्थ कभी भी नहीं। उसका अर्थ होता है प्रापण, यानी ले जाना, पहुंचाना, ये अर्थ होता है उसका। तो फिर नदी वहती में कैसे संगति होगी इसकी? इसका अर्थ तो प्रापण है, तो नदी वहती में इसकी संगति होगी इसी सिद्धांत से। किस सिद्धांत से? ये धातु नाम अनेकार्थत्वं भवति, कि धातुओं के अनेक अर्थ होते हैं, एक ही अर्थ होता है ऐसा नहीं है। परंतु वो धातु के अनेक अर्थ भी मन चाहे हमारी मर्जी से नहीं होते हैं। वो वांग्मय में, वो प्रयोग परिपाटी, वो भाषा की मर्यादा, उस परंपरा में रह करके ही धातुओं के अर्थ होते हैं। ये सिद्धांत हमें समझना है। अवगम्यते है? अब महोदय, सर्व इति हिंसायाम् इत्यर्थे भवति इति अपि च सृजति इति सृ अस्ति खलु, ततः अपि सर्व इति भवितुमर्हति खलु। तदुक्तं, गतपर्याये सृ धातोः अपि व्युत्पत्तिभेदः उक्तः। अतः गतपाठे तदर्थमेव स्वीकरणीयं खलु। गतपाठे सृ धातु, गत्यर्थकात् धातोः अपि सिद्धिः उक्ता अस्ति। तत्तु समीचीनम्। साक्षात् सर्वधातुरपि धातुरपि स्वीकृतश्चेत् तत्र धातूनाम् अनेकार्थत्वं भवति इति तावदेव उच्यते। तत्र शास्त्रं प्रमाणमस्ति। लोके व्यवहारः आसीत्। व्यवहारानुसारमेव भवति भाषा, हम्म। व्यवहारानुरूपमेव भवति व्याकरणम्। अग्रे अस्ति सुगतः तथा गतः, गतः कृतान्तः इति ज्ञानम् इत्यर्थे भवति। अब उसर्ग गच्छ इति धातु ज्ञानार्थे भवितुमर्हति। मूले गम्लु धातुः, तस्यापि ज्ञानम् इति अर्थं भजते।
आम् अत्रापि स एव विषयः अस्ति। तथागत इत्यादिषु सुगतः इत्यादिषु गम धातोः अनेकार्थत्वं स्वीकरणीयम्। सामान्यतया गत्यर्थः वर्तते, परन्तु एतादृशप्रयोगेषु ज्ञानार्थोऽपि स्वीकर्तुं शक्यते। अतः गतम् एतेन ज्ञानम् इत्यपि अर्थः गम्यते। अत्रापि धातूनाम् अनेकार्थत्वमेव कारणं भवति, अन्यत् किमपि न। स्पष्टम्? स्पष्टं महोदय। इत्युक्ते महोदय गम्ल इति यः धातुः अस्ति, मूलधातुः, तस्य अर्थ अपि ज्ञानम् अस्ति महोदय, ज्ञानार्थे प्रयोक्तुं शक्यते। भोः तदेव खलु वदन्नस्मि अहम्। प्रयोगं दृष्ट्वा अनेकार्थत्वं स्वीकृत्य ज्ञानार्थोऽपि गृहीतुं शक्यः। अस्तु। इत्युक्ते महोदय अत्र तु प्रत्ययान्त नो चेत् उपसर्गेण सह ज्ञानार्थः। मम प्रश्नः अस्ति मूलधातु अपि, इत्युक्ते यदि गच्छति इति अहं वदामि तत्र महोदय ज्ञानार्थम् अर्थ तथा अपि तथागतम् इत्यत्र कुत्र उपसर्गः स्वीकृतः भवता? तथागत इति शब्दस्य कथम् न इत्युक्तः विग्रहं वदतु। न न महोदय, अत्र गत इति इत्युक्ते तत्र तप्रत्ययान्तस्ति न महोदय। अवगतवान् भवान् वदन् अस्ति खलु उपसर्गबलेन वा ज्ञानार्थः भवेत्। भवान् आदौ तथागतः एतस्य विग्रहं वदतु, यः विग्रहः मया उक्तः आसीत् अथवा व्याख्यायां दर्शितः आसीत्। स्मरति वा? तथा गता, तथा इत्युक्ते महोदय अहं स्पष्टरूपेण तु न स्मरामि महोदय, किन्तु पश्यतु, तथा सत्यं गतं ज्ञानं यस्य। शोभनं गतम् अत्र पश्यतु। शोभनं गतं ज्ञानं स्पष्टतया लिखितवान् अस्ति व्याख्या। दृश्यते वा स्क्रीन्? शोभनं, एकनिमिषं। शोभनम् इत्यस्य अर्थः अस्ति सु। गतं, हा गतम् अर्थात् गतम् इज इक्वल टू ज्ञानं। गतं ज्ञानं यस्य। आ रही बात समझ में? आम् नहीं महोदय, एवमेव एवं अत्र पश्यतु, अत्र एवं पश्यतु। तथा अर्थात् सत्यं, गतम् अर्थात् ज्ञानं यस्य। तर्हि अत्र कोऽपि उपसर्गः नास्ति। शुद्धः गम् धातुः अस्ति, तस्मात् क्तप्रत्ययः अस्ति, तस्य ज्ञानार्थः कृतः अस्ति। तर्हि किं ज्ञायते अनेन? प्रकृते धातूनाम् अनेकार्थत्वात् ज्ञानार्थोऽपि स्वीक्रियते गम् धातोः। अस्तु। अत्र महोदय एतत् गत इति शब्दः अस्ति, अत्र त इति प्रत्ययेन सह महोदय ज्ञानार्थम् इति बोधयितुं शक्यते। कृतप्रत्ययस्य प्रत्ययस्य अर्थः भिन्नः भवति खलु, धातोः अर्थः भिन्नः भवति। भवान् कृदन्तं पठितवान् किञ्चित् वा? किञ्चित् आम् महोदय, किञ्चित्। हा, क्तप्रत्ययः केषु केषु अर्थेषु भवति? तत् मूलतः महोदय तत्र तयोः इत्युक्ते अ, भावे नो चेत् कर्म, त्रयः पुनश्च प्रसिद्धाः अर्थाः सन्ति, भावः, कर्म, कर्ता। कर्ता। अस्तु प्रकृते कर्म कर्मार्थे अपि स्वीकृतं चेत् तर्हि तत् कर्म किं? ज्ञानं। तर्हि शुद्धं कर्म अर्थः अपि स्वीकृतश्चेत् तर्हि तत् ज्ञानमेव इति अर्थः कुतः? ज्ञानमिति अर्थस्तु धातोः खलु लप्स्यते। अस्तु अस्तु महोदय, इदानीं अस्तु पठनम् इति अस्ति खलु, पठनशब्दः अस्ति। पठधातोः ल्युट् प्रत्ययः, ल्युट् प्रत्ययस्तत्र भावार्थे अस्ति। परन्तु पठनक्रिया इति अर्थः कुतः लभ्यते? धातुः खलु ग्राह्यः भविष्यति। तद्वत् प्रकृते अपि गतमित्यत्र क्तप् प्रत्ययः कृत् प्रत्ययः, तस्य एकः अर्थः वर्तते, धातोः एकः अर्थः भवति। उभयोः समेकितेन अर्थेन, उभयोः सङ्गमेन कश्चन एकः अर्थः प्रकटितः भवति। नाम तादृशं कर्म येन कश्चन बोधः जायते। ज्ञा इत्यत्र, ज्ञानम् इत्यत्र ज्ञाधातुः, तत्र तस्यापि कः अर्थः? अवबोधः, बोधः, अवगमनम् इति भावः। अतः क्तप्रत्ययेनैव अत्र ज्ञानार्थः लभ्यते, धातु का कोई रोल ही नहीं है इसमें, तथा न भवति। क्तप्रत्ययस्य त्रयः एव अर्थाः, कर्ता कर्म भावः। ज्ञानार्थस्तु केवलेन प्रत्ययेन ज्ञानार्थः लभ्यते वा? न न न सुतरां लभ्यते। यतः कर्तारः तु अनन्ताः, कर्माणि अनन्तानि, भावाः अनन्ताः। अतः धातोः सकाशात् तत्र अनेकार्थत्वं स्वीकृत्य ज्ञानार्थः ग्राह्यः एव भविष्यति। अवगतं वा?
अवगत महोदय, पुनः चिन्तयिष्यामि महोदय। हाँ, चिन्तयतु। धन्यवादः। अग्रे भवान् कथयति अद्वयवादी इत्यत्र णिनि प्रत्ययः आवश्यकाधमण्ययोः इति सूत्रेण उक्तः। भवता अस्तु, हाँ, भवता वर्गे ओरावश्य इति सूत्रेण उक्तः इदं सूत्रं णेत् प्रत्ययस्य कृते इदं। पश्यतु भोः, किं भवति, भवता पुनः रिकार्ड् यदि श्रुतं स्यात् मया तत्र ओरावश्यके इति दोषेण एकवारम् उक्तं, पश्चात् उक्तम् ओरावश्यके इति न, ओरावश्यके न, परन्तु आवश्यके अर्थे। तस्मिन् समये अहं सूत्रं विस्मृतवान्, सत्यं वदामि। एतद् आवश्यकाधमण्ययोर्णिनिः इति कदाचित् किं भवति, प्रवाहे वयं किमपि वदन्तः स्मः यदि, बहवः विषयाः आयान्ति गच्छन्ति, बुद्धे विस्म्रियन्ते। परन्तु यदा मया ओरावश्यके उक्तं, तत्र यदि भवान् अवधानेन शृणोति गतपाठस्य पाठध्वनौ, अनुक्षणं मया उक्तं न, अहं सूत्रं विस्मृतवान्, परन्तु मया उक्तं न ओरावश्यके न आवश्यके इति, नाम आवश्यके अर्थे इति तत्र मम अभिप्रायः। ओरावश्यके इति तु अत एव तत्र न अनुक्षणम् उक्तवान्, मम बुद्धिः गता नैव। एतत्तु भिन्नसूत्रविधः एकं वर्तते, परन्तु णिनि प्रत्ययविधायकम् अन्यत् सूत्रम् अस्ति। तत्तु व्याख्यायां स्पष्टतया तत्र सूत्रसङ्ख्या दत्ता एव अस्ति, अतः भवता ज्ञातं चेत् सम्यक्, क्लेशः नास्ति। अग्रे भवता वर्गे अस्तु, दशबलः इति षड्बलानि स्पष्टं, दशबलानि अपि उक्तानि खलु। एषा किं कथयति, दशसु दिक्षु बलं यस्य स दशबलः। अस्तु, तदपि शक्यते, दशसु दिक्षु बलं व्यधिकरणबहुव्रीहिः भवति, परन्तु दशानि बलानि अपि उक्तानि इति अहं स्मरामि। तिष्ठतु एकक्षणं, दशबलः अत्र आगच्छति, लोकं जयति, हा, एतत्तु षट्, हा, अत्र पश्यतु, अत्र पश्यतु, दानं गतपाठेपि परिगणितानि। भवतः प्रश्नः कः अस्ति, षड्बलानि तु स्पष्टानि, षड्विज्ञा इत्यनेन अन्यानि के, हा, अस्तु, अत्र पश्यतु, दानम् एकं, शीलं, क्षमा गणयन् भवतु, क्षमा त्रीणि जातानि, वीर्यं, ध्यानं, प्रज्ञाबलम् अथवा प्रज्ञा इति पृथक्तया स्वीकरोतु, 6 हो गए, उपायः, प्रणिधिः 8, ज्ञान 9। हाँ, फिर इसमें हम हमें बल अतिरिक्त लेना होगा। देखो फिर से चलो, ज्ञान, दान 1, शील 2, क्षमा 3, वीर्य 4, ध्यान 5, प्रज्ञा 6, बल 7, उपाय 8, प्रणिधि 9 और ज्ञान 10। साक्षात गणितानि सन्ति खलु, 10 प्रकार के बल यहाँ पर गिने ही हुए हैं, शायद ये भी नहीं आपने सुना ढंग से। अस्तु, कदाचित् अस्तु महोदय, भ्रमः महोदय, जातः। हाँ हाँ हाँ, ब्रह्मा जातः महोदय, धन्यवादः महोदय। अस्तु, अन्यः कोऽपि प्रश्नः अद्यतनपाठं पुरस्कृत्य? महोदय, अद्यतन पाठे महोदय यः सर्व अर्थे सिद्ध इत्युक्ते महोदय को अर्थः सिद्ध? किमिति स- स- प्रश्नं स्पष्टं वदतु। सर्व सर्व अत्र महोदय द्वितीयः पर्यायः दत्तः, सर्व अर्थ सिद्धः। सर्वार्थसिद्धः, आम्। सिद्ध सिद्ध इत्युक्ते महोदय को अर्थः, यदि हिंदी भाषायां महोदय? सभी अर्थ सिद्ध हैं, निष्पन्न हैं, मतलब कि बोलते हैं ना कि इसकी सिद्धि हो चुकी है। पीछे हमने सिद्ध सिद्ध शब्द की व्युत्पत्ति, एक ये भी तो व्युत्पत्ति पढ़ी थी ना, सिद्धि, सिद्धि अस्य अस्ति इति सिद्धः, सिद्धि जिसकी हो गई, सिद्धि नाम निष्पत्ति। अब जैसे आपने अभी 10 बजे भोजन किया, तो 10 बजे भोजन करने से ऊपर पहले 9:30 पौने 10 बजे तक आपने पाक की सिद्धि कर ली, मतलब कि वो तैयार हो गया है। तो सभी अर्थ तैयार हैं जिसके, सिद्ध हो चुके हैं, निर्मित हो चुके हैं, बुद्ध्यारूढ़ हो चुके हैं, निष्पन्न हो चुके हैं इति अर्थः। इदानीं अस्तु महोदय। इदानीं हाँ, भवता वदतु महोदय। परमात्मनः अर्थः करणीयः अस्ति। परमात्मनः अर्थः द्विधा भवितुमर्हति। एकं तु वाचा, हाँ जी, शास्त्र में परमात्मा ऐसा है, आकाशवत् स, हर एक जगह व्यापक है, लेना देना है, सभी वस्तुओं में विद्यमान है, एषः तु वाचिकः अर्थः। द्वितीयः भवति अनुभवगतः अर्थः, सः जातः वा, यदि जातः तर्हि यस्य जायते सः योगी भवति, यस्य न जायते तर्हि सः तेन इतोपि कर्माणि उत्तमानि साधना च करणीया वर्तते। अतः सिद्धः नाम निष्पन्न, हाँ, हो गया है, सामान्य अर्थ हिंदी में बोलूं तो हो गए, सभी अर्थ जो है हो गए हैं, सभी अर्थ जान लिए हैं जिन्होंने, सिद्ध हो चुके हैं जिनके, ऐसे वे शाक्य मुनि सर्वार्थ सिद्ध हैं।
अवगम्यते? अस्तु, अवगम्यते महोदय, अन्यत् अवगम्यते, वदतु। अवगम्यते। हाँ जी, अन्येषां कोऽपि प्रश्नः मान्यः? महोदय इदानीं न प्राप्यते, परन्तु केनचित् श्लोके, हम्म, कस्यचित् श्लोके हम्म, वीर्य इति आसीत् खलु? आमां। कुत्र अस्ति तत्? तत्र अवि पूर्वश्लोकेषु आसीत् वा? वीर्य इति कुत्र दृष्टं मया इति? शास्तामुनिः दैत्यं गौतमबुद्धस्य अपरं नाम आसीत्। दानमाश एते तो एतदागतं सर्वज्ञा गौतमबुद्धधर्मान्तः समन्तपुत्र भगवान् मार्गलोकिनः सर्व मुनीन्द्रः श्रीगणः शास्तामुनिः एतत् जातम्। अग्रे अद्य अस्माभिः वदतु प्रश्नः कः? तत्र वीर्य इति तु सम्यक्, आवीर्य इति किमपि आसीत्, और अवीर्य, अवीर्य अवीर्य इति तु नेगेटिव् श्लोकसङ्ग्रहः। अर्थे भवति खलु? तदेव श्लोकं न पश्यामि इदानीं, कुत्र दृष्टवती इति न स्मरामि। साक्षात् तत्रैव टैप् कुर्मः अष्टाध्यायी.com मध्ये तिष्ठति। कुत्र अस्ति अत्र कोशाः कुत्र सन्ति? एकक्षणं अवीर्य वा आवीर्य वा? आवीर्य इति किमपि भवति वा? पश्यन्तु न अवीर्य इत्यस्य अवीर्य आवीर्य इति भवति वा? नैव न न वीरः अवीरः अवीरस्य भावः आवीर्यम् इति भवितुम् अर्हति अथवा निर्गतं तत्तु नेगेटिव् अर्थे अस्ति। आसमन्तात् वीर्यम् आ आवीर्यम् इति किमपि अर्थः निर्गन्तुं शक्यते, परन्तु एकवारं सन्दर्भः लभ्यते खलु कुतः अस्ति। एकवारं कोशान्वेषणे कथं कोशान्वेषणं भवति अत्र संस्कृत.com इत्यत्र वा? अस्तु अत्र तत्र नास्ति महोदय, हा, रैट् सैड् यत् अस्ति अस्तु तत्र रैट् सैड् सूत्रभेदाः सन्ति, तत्रैव अस्ति। एकक्षणं यत् धातुपाठः दृश्यते तत्रैव अमरकोशः अपि अस्ति। लिङ्गानुशासनं, सूत्रपाठः शब्दपाठ लिङ्गानुशासनं। लिङ्गानुशासनम् इत्यत्र वा? प्रायः कोशान्वेषणम् अमरकोशः अत्र अस्ति। अमरकोशः अस्ति, क्षम्यतां। पश्यामः वीर्य कहाँ है भाई? हाँ, वीर्य अतिशय रेतस् बलं प्रभावः। अस्तु महोदय, भवती अन्विष्य वदतु एकवारं। गणे महोदय, अच्छा। बलम् इत्यर्थे महोदय प्रायः न अर्थः बहवः यत्र सन्ति। बलम् इत्यस्य चर्चा अस्ति महोदय, तत्रैव अहं मन्ये महोदय आवीर्य ही टाइप कर लेते हैं सीधा। दश बल इत्युक्ते। अच्छा तत्र वा? हाँ, दशबल इत्यत्र वा? एकक्षणं पश्यामि। हम्म, आम् आम्, तत्र तत् अच्छा अच्छा अत्र एक दशबल इत्यत्र सत्यं। तत्र सन्ति खलु? हाँ, दानं शीलं क्षमा वीर्यं ध्यानबलानि ध्यानप्रज्ञाबलानि च उपायः प्रणिधिर्ज्ञानं दश बुद्धबलानि वै। हाँ, अत्र अस्ति खलु वीर्यं? वदतु अत्र का शङ्का अस्ति? कुत्र अस्ति महोदय? अत्र स्क्रीन् दृश्यते? ध्यानप्रभा बलानि प्राणि, हा हा हा, दश बुद्धबलानि शीलं क्षमा क्षमा वीर्यम् इति वा? हम्म, अस्तु, वीर्यम् इत्येव अस्ति। अस्तु अस्तु, अस्तु। क्वचित् पाठभेदः भवति मया लक्षितश्चेत् सूचयतु। अवीर्यम् इति मया दृष्टं, तदेव मम शङ्का अभवत्। अवीर्यम् इति तु नेगेटिव् अर्थे हाँ हाँ, अस्ति, किमर्थं तस्य नाम अवीर्यम् इति अस्ति इति यदि कृत्वा। तथा दृष्टं तत्र अवीर्यम् इति तत्रापि बलं पासिटिव् तत्रापि पासिटिव् अर्थः भवति। वदामि कथं। यथा उत्तमः अजित् अनुत्तमः, इति शृणोतु, यथा उत्तमः अनुत्तमः। हा, उत्तमः अर्थात् उत्तमः, अनुत्तमः नाम अविद्यमानः उत्तमः अस्मात्, अर्थात इससे कोई उत्तम ही नहीं है। एषोऽपि ओ अर्थः भवति अस्तु। बहुव्रीहि पक्षे। सम्यक्। हा, नहि तत्पुरुष पक्षे तो न उत्तमः अनुत्तमः। एवमेव अवीर्यम् इत्यत्र नेगेटिव् अर्थो अपि भवति, पासिटिव् अर्थो अपि भवति। यदि तत्पुरुषं स्वीकरोति तर्हि न वीर्यम् अवीर्यं, बहुव्रीहिं यदि स्वीकरोति अविद्यमानं वीर्यम् अस्मात्,
कि इससे बढ़ करके तो वीर्यम अर्थात वीरता ही नहीं है अस्तु किसी की। एवं समासभेदेन अर्थभेदः भवति। अस्तु तथापि पाठभेदः यदि अस्तु भवत् लक्ष्येत सूचयतु विचारयिष्यामः। हा सूचयामि। तर्हि अस्तु अद्यतनपाठः बहु अग्रे ब्रह्मणः धन्यवादः। नाम्नाम् आरम्भः भविष्यति। इतः वयम् अग्रिमभानुवासरे द्रक्ष्यामः। मङ्गलं कुर्मः तर्हि, यदि अन्यः प्रश्नः कोऽपि नास्ति। ॐ यस्य ज्ञानदया सिन्धोरगाधस्यानघा गुणाः सेव्यतामक्षयो धीराः सश्रिये चामृताय च। एवञ्च अमरकोशः इत्याख्यस्य ग्रन्थस्य तत्र प्रथमकाण्डस्य प्रथमवर्गस्य 14 एष पाठः अस्माकं क्रमे सम्पन्नः। अग्रिमे पाठे पुनः अग्रिमं विषयमादाय उपस्थिताः भविष्यामः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः।